मम नमः। मम नाम पार्वती दला बेहेरा। अहम केंद्रीय संस्कृत विश्वविद्यालय श्री सदाशिव परिसरे शिक्षाचार्य द्वितीय वर्षं तृतीय सत्रार्धे पठामि। मम अनुक्रमाङ्क 43। तृतीय पत्रे मम विषयः वर्तते नेतृत्वं सिद्धान्ताः। नेतृत्वस्य ग्रेट्मेन् सिद्धान्ताः। अस्य सिद्धान्तानुगुणं नेतृत्वं जन्मतः एवं भवति, न तु शिक्षाया साधितुं शक्यते। किं कानिचिन् जनाः के स्वभावतः एवं असाधारणगुणयुक्ताः भवन्ति, ते एव महान् नेता भवन्ति। ते जनाः असाधारण धैर्य, बुद्धि, चरित्र तथा अलौकिक शक्त्या समाजं, राजनीति, इतिहास च रचयन्ति। नेतृत्वं क्षमता आन्तरिक भवति, अतः महान् नेता जन्मग्रहणं कुर्वन्ति, तेषां निर्माणं न भवति। अस्य सिद्धान्तस्य प्रधानविचाराः: प्रथमतः जन्मजात नेतृत्वं शक्तिः। नेतृत्वं देवदानं, न तु शिक्षाया वा प्रयत्नं फलति। द्वितीयतः महापुरुषकेन्द्रितदृष्टिकोणः। इतिहास किञ्चित् महान् पुरुषैः एवं परिवर्तते इति अस्य मतस्य मतं। तृतीयतः असाधारणं व्यक्तित्वं। नेतृत्वम् असाधारणशक्तिः, विवेकः, साहसः, प्रभावं भवति इत्यादिकं धत्ते। सङ्कटेषु उद्भवः सङ्कटकालः आगच्छति चेत् असाधारणजनाः स्वतः अभ्युदयः नेतृत्वं वहन्ति। नेतृत्वस्य विशेषसिद्धान्तः। एषः सिद्धान्तः नेतृत्वविचारस्य अत्यन्तं प्रसिद्धः प्राचीनश्च सिद्धान्तः अस्ति। अस्मिन् सिद्धान्ते विशेषगुणाः, यानि जन्मतः वा व्यक्तित्वं निहितानि गुणाः नेतृत्वस्य मूलकारणानि इति प्रतिपादितम्। सिद्धान्तस्य मुख्यभावः: विशेषगुणः सिद्धान्तः वदति नेता विशेषैः जन्मजातगुणैः विशिष्यते। एते गुणाः स्वतः अन्येभ्यः पृथक् कुर्वन्ति तथा नेतृत्वं योग्यं कुर्वन्ति। नेतृत्वं मुख्यतः व्यक्तित्वं गुणानाम् आधारेण निर्धार्यते, न तु केवलं परिस्थित्याधारेण। विशेषगुणाः यथा शारीरिकगुणाः, आत्मविश्वासः, स्वास्थ्यस्य ऊर्जा, संयोगस्य सिद्धान्तः, मानसिकगुणाः, बुद्धिमत्ता, तर्कशक्तिः, समस्यासमाधानकौशलं। व्यक्तित्वस्य गुणाः: आत्मविश्वासः, साहसं, दृढता, ईमानदारी इत्यादयः। सामाजिकगुणाः: सम्प्रेषणं कौशलं, सहानुभूतिः, प्रेरणाशक्तिः, सामाजिक संवेदनशीलता। नैतिकगुणाः: नैतिकता, न्यायप्रियता, विश्वसनीयता। संयोगस्य सिद्धान्तः। अस्य सिद्धान्तानुगुणं व्यक्तिः परिस्थित्यानुगुणं संयोगेनैव नेता भवति। किमपि व्यक्तिः नेता भवितुं संयोगः तदा मिलति यदा तस्य पार्श्वे निम्नतिस्रः परिस्थितयः उत्पन्नाः भवति। व्यक्तेः श्रेष्ठं व्यक्तित्वं योग्यता, सङ्कटकाले समस्यासमाधानार्थं स्वयोग्यता प्रदर्शनार्थम् अवसरप्रदानम्। अयोग्यताया सिद्धान्तः: मनुष्यस्य यदा किमपि एकं क्षेत्रम् अयोग्यता भवति, तदा सः अन्य एकक्षेत्रे सम्यक् प्रदर्शनं कृत्वा नेता भवति। यथा सचिन् तेण्डुल्कर् अध्ययने तस्य प्रदर्शनं सम्यक् नास्ति, परन्तु कन्दुकक्रीडायां तस्य प्रदर्शनं समीचीनम् अस्ति। सन्तुलनस्य सिद्धान्तः। समूहप्रक्रिया सिद्धान्तः। नेतृत्वस्य सामान्यं सिद्धान्तः: स्वीक्रियता, श्रवणक्षमता, उद्भावकता, सम्प्रेषणं, निरन्तरदक्षता।